ओम महाकालिकाये नमः। ओम श्री महाकाल अग्निहोत्रम ओम ओम అగ్నిహోత్రం ప్రారంభం చేస్తున్నాము. అందరు ఎక్కడ ఉన్నా కూడా నా శబ్దం వినిపిస్తే నాతో పాటు ఓంకారం అందరు చేయండి 3 సార్లు. ఓం వచ్చింది. చలో అగ్నిహోత్రంలో నా శబ్దం ఎంతమంది వినిపిస్తుందో ఆర్య సమాజం ఆధ్వర్యంలో అగ్నిహోత్రము ప్రారంభిస్తున్నాము. 3 సార్లు ఓంకారంతో స్టార్ట్ చేద్దాం. ఓ स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। तूने हमें उत्पन्न किया, पालन कर रहा है तो तुझसे ही पाते प्राण हम। दुखियों के कष्ट हरता है तो तेरा महान तेज है। छाया हुआ सभी स्थान, सृष्टि की वस्तु वस्तु में तू हो रहा है विद्यमान। तेरा ही धरते ध्यान हम, मांगते तेरी दया। ईश्वर हमारी बुद्धि को श्रेष्ठ मार्ग पर चला। भगवन हमारी बुद्धि को श्रेष्ठ मार्ग पर चला। ओम भूर्भुवः स्वाहा तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि यो यो नः प्रचोदयात्। ओम ओम आचमन।
ॐ अमृतोपस्तरणमसे स्वाहा ॐ अमृतापिधानमसे स्वाहा ॐ सत्यं यशः श्रीर्मयि श्रीः श्रतां स्वाहा ॐ वाङ्म आस्येस्तु ॐ नसोर्मे प्राणोस्तु ॐ अक्ष्णोर्मे चक्षुरस्तु ॐ कर्णयोर्मे श्रोत्रमस्तु ॐ बाह्वोर्मे बलमस्तु ॐ ऊर्वोर्म ओजोस्तु ॐ अरिष्टानि मेङ्गानि तनोस्तन्वामे सहसन्तो अधेश्वरस्तुति प्रार्थनोपासना मन्त्राः ॐ विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव ॐ हिरण्यगर्भः समवत्तदाग्रे भूतस्य जातः पतिरेक आसीत् सदाधार पृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेम ॐ य आत्मदा बलदा यस्य विश्व उपासते प्रशिशं यस्य देवाः यस्य छायामृतं यस्य मृत्योः कस्मै देवाय हविषा विधेम ॐ यः प्राणतो निमिषतो महित्वैकैद्राज क्षे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम ॐ येन द्योरुग्रा पृथिवी च दृढा येन स्वस्तभितं येन नागः यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम ॐ प्रजापतेन त्वदेतान्यन्यो जातानि परिता बभूव कामास्तेजोमस्तन्नो अस्तु वयं स्यामपतयो रयीणाम् ॐ स नो बन्धुर्जनिता सविधात् धामानि वेद भुवनानि विश्वा यत्र देवा अमृतमानशानास्तृतीये धामन्नध्यैरयन्त ॐ अग्नेनय सुपधाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठां ते नम उक्तिं विधेम इति ईश्वरस्तुति प्रार्थनोपासना मन्त्राः ॐ अग्निमीले पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नधातमम् ॐ सनः पितेव सूनवेग्ने सोपायनो भव सजस्वानः स्वस्तये ॐ स्वस्ति नो मिमितामश्विना भगः स्वस्ति देव्यदितिरनर्वणः स्वस्ति पूषा असुरो दधातु नः स्वस्ति द्यावा पृथिवी सुचेतुना ॐ स्वस्तये वायुमुपभ्रमामहे सोमं स्वस्ति भुवनस्य यस्पतिः बृहस्पतिं सर्वगणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः ॐ विश्वे देवानो अद्य स्वस्तये वैश्वानरो वसुरग्ने स्वस्तये देवा अवन्त्रिभवा स्वस्तये स्वस्ति नो रुद्रः पात्वं हसः ॐ स्वस्ति मित्रावरुण स्वस्ति पथ्ये